गणपतिगुं हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् श्रीमहागणाधिपतये नमः। अस्य श्रीरुद्रस्य प्रश्नस्य अघोर ऋषिः अनुष्टुप्-छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स एष रुद्रो देवता अग्निक्रतुजरमायामिष्टकाया गुंसतरुद्रीये जपाभिषेके विनियोगः। नमः शम्भवे च अग्निहोत्रात्मने अङ्गुष्ठाभ्याम् नमः। मयोभवे च दर्शपूर्णमासात्मने तर्जनीभ्याम् नमः। नमः शङ्कराय च चातुर्मास्यात्मने मध्यमाभ्याम् नमः। मयस्कराय च निरूढपशुबन्धात्मने अनामिकाभ्याम् नमः। नमः शिवाय च ज्योतिष्ठोमात्मने कनिष्ठिकाभ्याम् नमः। शिवतराय च सर्वकृत्वात्मने करतलकरपुष्ठाभ्याम् नमः। नमः शम्भवे च अग्निहोत्रात्मने हृदयाय नमः। मयोभवे च दर्शपूर्णमासात्मने शिरसे स्वाहा। नमः शङ्कराय च चातुर्मास्यात्मने शिखायै वषट्। मयस्कराय च निरूढपशुबन्धात्मने कवचाय हम्। नमः शिवाय च ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषट्। शिवतराय च सर्वकृत्वात्मने हस्त्राय फट्। भूर्भुवस्सुवरोमिति दिग्बन्धः ध्यानम् आपातालनभस्तरान्तभुवनब्रह्माण्डमाविस्फुरत् ज्योतिष्पाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः हस्तोकाप्लुतमेकमीशमनिशम् रुद्रानुवाकाञ्जपन् ध्यायेदीक्षितसिद्धये ध्रुवपदम् विप्रोऽभिषिञ्चेत् शिवम्। ब्रह्माण्डम् व्याप्तदेहाभसितहिमरुचा भासमाना भुजङ्गैः कण्ठे कालाः कपर्दाः कलितशशिकलाश्चण्डकोदण्डहस्ताः त्र्यक्षा रुद्राक्षमालासु ललितवपुषशाम्भवामूर्तिभेदाः रुद्राश्रीरुद्रसूक्तप्रकटितविभवानः प्रयच्छन्तु सौख्यम्। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतो दैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। या दैषः शिवतमा शिवम् बभूवते धनुः शिवा शरव्या यातभतया न रुद्रमृडया। या ते रुद्रशिवा तनोरघोरा पापकाशिनी त्वया नस्तनुभाषन्तमया गिरिशन्ताभिजागसीः। यामिषुम् गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रताम् कुरु माहि पुंसीः पुरुषम् जगत्। शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मकुम् सुमना असत्। अध्यवोचदधिभक्ता प्रथमो दैव्याभिषक् अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः। असंयस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः। ये चेमागुम् रुद्रा अभितो दिक्षुः श्रिताः सहस्रशो वैशागुम् हेदयीमहे। असंयोभसर्पतिनीलग्रीभो विलोहितः उदैनम् गोपा अदृशन्नदृशन्नुदहार्यः। उदैनम् विश्वाभूतानि सदृष्टो मृडयादिनः। नमो अस्तु नीलग्री